वेलकम टू ईपीजी पाठशाला। मम नाम जय रामकृष्णः इति तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य व्याकरण विभागे आचार्योऽस्मि। सम्प्रति महाभाष्यस्य नवाह्निक मध्ये प्रथमाह्निकस्य पाठः प्रचलति। अद्य विचार्यमाणाः ये मुख्यांशाः सन्ति पाठे ते एवं सन्ति। प्रतिपदपाठस्य प्रस्तावना, प्रतिपदपाठ निराकरणम्, उत्सर्ग अपवादत्व समाश्रयणम्, जाति व्यक्ति पक्ष विषयिणी शंका, पक्षद्वयेपि भाष्यकाराणां सम्मतिः। अस्य पाठस्य आरम्भात् प्राक् उपोद्घातत्वरूपेण किञ्चिदिव प्रस्तूयते। व्याकरणशास्त्रस्य प्रधानं लक्ष्यं भवति शब्दानाम् अनुशासनम्। अत एव भगवतः पतञ्जलेः मुखारविन्दात् आद्यं वाक्यम् इत्थं निःसृतं यथा अथ शब्दानुशासनम् इति। एतावत् किं जातं, शब्दानाम् अनुशासनम् अत्र क्रियते इति। शब्दाः इत्युक्ते अतीते पाठे इदम् अस्माभिः विचारितं, किं साधुशब्दानाम् उपदेशः कर्तव्यः उत असाधुशब्दानां पाठः कर्तव्यः इति प्रश्ने जाते सति पूर्वं समाहितमासीत् यथा लघुत्वात् साधुशब्दोपदेश एव इति। गौः, अश्वः, पुरुषः इत्येवं प्रतिपदपाठः कर्तव्यो वा इति संशयः। नाम संशयस्य कारणं किम् इत्युक्ते, भवद्भिः पूर्वमुक्तं साधुशब्दानाम् एव उपदेशः कर्तव्यः लघुत्वात् इति सत्यं। तर्हि सम्पूर्णे संस्कृतवाङ्मये यावन्तः साधुशब्दाः सन्ति तेषां सर्वेषामपि उपदेशः कर्तव्यः। तदेव प्रतिपदपाठः। पदं पदं प्रतिपदं नाम एकैकस्यापि शब्दस्य पाठः कर्तव्यः इति संशयः आगतः। तदानीं तथा नैव कर्तुं शक्यते। उत्सर्गापवादसूत्रप्रक्रियाद्वारा साधुशब्दानां ज्ञानं भवति इति। अयं विचारः अस्मिन् पाठे करिष्यते। एवमेव वैयाकरणानां मते किं जातिः पदार्थः उत द्रव्यम् इति शङ्का, उभयमपि वैयाकरणानां सम्मतम् इति निरूपणम् इत्येते अंशाः अस्मिन् पाठे विचार्यन्ते। तत्र प्रतिपदपाठस्य प्रस्तावना एवं रीत्या भाष्ये कृता यथा अथ एतस्मिन् शब्दोपदेशे सति किं शब्दानां प्रतिपत्तौ प्रतिपदपाठः कर्तव्यः। गौः, अश्वः, पुरुषः, हस्ती, शकुनिः, मृगः, ब्राह्मणः इत्येवमाद्याः शब्दाः पठितव्याः इति शङ्का कृता। नाम शङ्कायाः आशयः अयम्, एतस्मिन् शब्दोपदेशे सति इत्युक्ते लघुभूते शब्दोपदेशे कर्तव्यत्वेन व्यवस्थापिते सति इति। नाम लघुभूतः साधुशब्दोपदेशः इति कथं ज्ञायते इत्युक्ते अतीते पाठे अयं विचारः कृतः आसीत्। नाम
किं साधूनां शब्दानाम् उपदेशः कर्तव्यः उत अपभ्रंशानां शब्दानां पाठः कर्तव्यो वा इत्युक्ते भाष्यकारैः समाहितमासीत् अन्यतरेण इत्युक्ते साधुशब्दानाम् उपदेशेन वा असाधूनां शब्दानाम् उपदेशेन वा अभीष्टार्थः सिद्ध्यति इति येन केनापि प्रकारेण स्वीकर्तुं शक्यते इति समाहितमासीत्। तत्र पुनः शङ्का विहिता, भवतु उभयोपि स्वीकर्तुं शक्यते, किन्तु किं पुनरत्र ज्यायः, नाम किं मतं ज्यायः इति भवान् मन्यते? साधुशब्दानाम् उपदेशः क्रियते चेत् तस्य प्राशस्त्यं वा उत तं पक्षं परित्यज्य असाधूनां शब्दानाम् उपदेशे सः पक्षः प्रशस्तो वा इति चेत् तदानीं तत्र व्यवस्थापितमासीत् लघीयान् शब्दोपदेशः गरीयान् अपशब्दोपदेशः एकैकस्य शब्दस्य बहवो उपभ्रंशाः तद्यथा गौः इत्यस्य गावी गोणी गोता गोपोतलिका इत्येवमादयः अपभ्रंशाः। अतः तदपेक्षया गौः इति एक एव साधुशब्द इति हेतोः लघुत्वात् साधुशब्दोपदेश एव कर्तव्यः इति पूर्वं व्यवस्थापितं भाष्ये। तदाश्रित्य अत्र प्रश्नः क्रियते, लघुभूते साधुशब्दोपदेशे कर्तव्यत्वेन व्यवस्थापिते सति शब्दानां प्रतिपत्तौ, अत्र शब्दानाम् इत्युक्ते साधुशब्दानाम् इत्यर्थः, प्रतिपत्तौ ज्ञाने, प्रतिपत्तिर्नाम प्रबोधः अथवा ज्ञानम्, एवञ्च साधुशब्दानां प्रतिपत्तौ कथं मार्गः अनुसरणीयः, नाम प्रतिपदपाठः कर्तव्यः वा कथम् इति शङ्का विहिता। अत्र समाधानमुक्तं, भोः प्रतिपदपाठः कथञ्चित् आश्रयितुं न शक्यते। तत्र उक्तं भगवता पतञ्जलिना, नेत्याः अनभ्युपायः एषः शब्दानां प्रतिपत्तौ प्रतिपदपाठः। एवं हि श्रूयते बृहस्पतिरिन्द्राय दिव्यं वर्षसहस्रं शब्दानां शब्दपारायणं प्रोवाच नान्तं जगाम बृहस्पतिश्च प्रवक्ता इंद्रश्चाध्येता दिव्यं वर्षसहस्रम् अध्ययनकालः न चान्तं जगाम किं पुनरद्यत्वे यः सर्वथा चिरं जीवति वर्षशतं जीवति। चतुर्भिश्च प्रकारैः विद्या उपयुक्ता भवति, आगमकालेन स्वाध्यायकालेन प्रवचनकालेन व्यवहारकालेन इति। तत्र च अस्य आगमकालेनैव आयुः पर्युपयुक्तं स्यात्, तस्मात् अनभ्युपायः शब्दानां प्रतिपत्तौ प्रतिपदपाठः। इत्येवं महता विस्तरेण भगवता पतञ्जलिना प्रतिपदपाठपक्षः निराकृतः। अत्र भाष्यपङ्क्तीनाम् अयमर्थः भवति, प्रतिपदपाठ निराकर्तुं सिद्धान्तिनः अयमभिप्रायः। नेत्याः इत्युक्ते प्रागुक्ता प्रतिपदपाठ प्रस्तावना न युज्यते इति ब्रवीति। कुतः इत्युक्ते शब्दानां प्रतिपत्तौ नाम शब्दानां ज्ञाने एषः प्रतिपदपाठः। प्रतिपदपाठः इत्युक्ते एकैकस्य शब्दस्य पाठः अनभ्युपायः न अभ्युपायः, नाम उपायः न भवति। नाम एकैकस्यापि शब्दस्य पाठं स्वीकुर्मः इत्युक्ते अयं तु उपायः नैव भवितुमर्हति। कुतः इत्युक्ते श्रुतिविरोधात्। सा च श्रुतिः इतः पूर्वमुक्ता एव। यथा बृहस्पतिरिन्द्राय इत्यारभ्य
न चान्तं जगाम इति पर्यन्ता सा श्रुतिः। अत्र अस्यां श्रुतौ सूक्ष्मतया वयं परिशीलयामश्चेत् प्रवक्ता बृहस्पतिश्च प्रवक्ता इत्युक्तम्। प्रवक्ता नाम अध्यापकः अथवा गुरुः। स तु अस्मदादिरिव साधारणः पुरुषः नास्ति, किन्तु विशिष्टः, सुरेशः, सुराणाम् ईशः, सुराणां गुरुः। अतः तादृशः विशिष्टः गुरुः तत्र वर्तते। अध्येता कीदृशः, छात्रः कीदृशः इत्युक्ते स तु देवनाथः, देवानां नाथः, देवानां पतिः, महेन्द्रः। कालः कियान् कालः स्वीकृतः प्रतिपदपाठस्य कृते इत्युक्ते दिव्यं वर्षसहस्रम् अध्ययनकालः इति। अत्र भाष्ये बृहस्पतिश्च प्रवक्ता इन्द्रश्च अध्येता इति च शब्दः प्रयुक्तः। अनेन च शब्देन अयमर्थः ज्ञायते, प्रवक्ता विशिष्टः, अध्येता विशिष्टः, कालोपि विशिष्टः इति। अथापि न समाप्तिं प्राप इति। अनन्तरं भाष्ये उक्तं किं पुनरद्यत्वे इति। अद्यत्वे नाम अस्मिन् काले तु कथञ्चिदपि अन्तं न भविष्यति इति सिद्धमेव। तत् कथं वक्तुं शक्यते भोः? बृहस्पतिः प्रवक्ता, इन्द्रः अध्येता, दिव्यं वर्षसहस्रम् अध्ययनकालः, तत्र नान्तं जगाम इत्युक्तं। भवतु तत्र प्रतिपदपाठः समाप्तो वा न वा, स विषयः अन्यः। इदानीम् अस्मदादिभिस्तु प्रतिपदपाठः आश्रयितुं शक्यते किल, किन्तु भवता उक्तम् अद्यत्वे तु न तथा इति। कुतः इति चेत् भगवता भाष्यकृता उक्तं यः कोऽपि पुरुषः कथञ्चिदपि नाम रसायनसेवनादिभिः सर्वैरपि प्रकारैः यदि चिरकालं जीवति, चिरम् इत्युक्ते चिरकालं जीवति, प्राणधारणं करोति यदि, तर्हि वर्षशतम् अर्थात् 100 वर्षाणि एव जीवति। नाम सर्वोऽपि मानुषः किं चिन्तयति, बहुकालं मया जीवनीयम् इति। किन्तु यदा आयुः वर्धमानं वर्तते, रोगादिपीडितः सः भवति। अतः तन्निवृत्तये नाम रोगादिपीडातः निवृत्तये रसायनादिकं बहु सेवते। तद्रीत्या रसायनादिसेवनेनापि चिरं जीवति इत्युक्ते चिरकालं जीवति इत्युक्ते नाम यः कोऽपि प्रयत्नः विधीयता नाम 100 वर्षाण्येव जीवति, ततः परं तु न जीवति। अस्मिन् प्रतिपदपाठप्रस्तावना वेलायां भगवता पतञ्जलिना परमकारुणिकेन विलक्षणः कश्चन अंशः अस्मभ्यम् उपदिष्टः। कोऽसौ अंशः इत्युक्ते चतुर्भिश्च प्रकारैः विद्या उपयुक्ता भवति इति। तद्विषयः किञ्चित् परिशील्यते। विद्या चतुर्भिः प्रकारैः उपयुक्ता नाम फलवती भवति। कथं? तैरेव निर्दिष्टम्। आगमकालेन, स्वाध्यायकालेन, प्रवचनकालेन, व्यवहारकालेन इति।
आगमकालेन इत्युक्ते आचार्याणां सन्निधौ अध्ययनकालेन। एवं द्वितीयः कालः अस्ति स्वाध्यायकालः। स्वाध्यायकालेन इत्युक्ते अभ्यासकालेन नाम मननकालेन इत्यर्थः। एवं तृतीयः कालः प्रवचनकालः इति। प्रवचनकालेन इत्युक्ते अध्यापनकालेन। चतुर्थः कालः व्यवहारकालः। व्यवहारकालेन इत्युक्ते यागाद्यनुष्ठानकालेन इति। नाम या कापि विद्या भवति चेत् चतस्रः अवस्थाः तस्याः भवन्ति। आदौ गुरुचरणानां सन्निधौ अध्ययनकालः इति यः कालः सः विद्यायाः एकः अंशः। अधीतस्य पाठस्य स्वाध्यायः कर्तव्यः नाम अभ्यासः कर्तव्यः नाम मननं कर्तव्यम् इति। अयं भवति द्वितीयकालः। तदनन्तरं शिष्याणां कृते उपदेशवेलायां प्रवचनकालः इत्युच्यते। सः तृतीयः प्रकारः भवति। व्यवहारकालः इत्युक्ते यत् अस्माभिः अधीतम् अधीतस्य यः अभ्यासः अभ्यस्तस्य यदध्यापनं तस्य सर्वस्यापि अंशस्य यागाद्यनुष्ठानकाले विनियोगः क्रियते चेत् तस्य व्यवहारकालः इति व्यवहारः। अनया रीत्या विद्यायाः चत्वारः प्रकाराः उपदिष्टाः भगवता पतञ्जलिना। चतुर्णां कालानां मध्ये अस्य इति भाष्य उक्तम्। अस्य नाम पुरुषस्य, आयुः नाम जीवनकालः, आगमकालेनैव पूर्वमुक्तं यश्च चिरं जीवति वर्षशतं जीवति इति। नाम सर्वोऽपि कालः आगम नाम आचार्याणां सन्निधौ अध्ययनकालेनैव पर्युपयुक्तं स्यात् नाम समाप्तं स्यात्। एतावता किं जातं विद्यायाः उच्छेदापत्तिः नाम चतुर्षु प्रकारेषु एकोऽपि प्रकारः न समाप्तः। कथम् इत्युक्ते अध्ययनार्थमेव कालः 100 वर्षाणि ततोप्यधिकं वा कालः तत्र अपेक्षते चेत् अनन्तरं कथं वा मननं, कदा वा अध्यापनं, कदा वा व्यवहारे आनयनम्। अतः आगमकालेनैव इत्युक्ते आचार्यसन्निधौ अध्ययनकालेनैव सर्वम् इदम् आयुः समाप्तं स्यात्। तथा सति विद्यायाः भङ्गः स्यात्। तस्मात् इत्युक्ते एतेभ्यः कारणेभ्यः शब्दानां प्रतिपत्तौ नाम शब्दानां ज्ञाने प्रतिपदपाठः इत्युक्ते एकैकस्य शब्दस्य पाठः नाम उपदेशः अनभ्युपायः इत्युक्ते कथमपि उपायः भवितुं नार्हति इति भाष्यकाराणाम् आशयः। एतावता शब्दानां प्रतिपत्तौ नाम ज्ञाने प्रतिपदपाठः कथञ्चिदपि उपायः न भवति इति कण्ठतः भगवता पतञ्जलिना निर्णीतम्। तर्हि शब्दानां ज्ञानार्थम् अन्यः कः उपायः, अन्या का वा गतिः अस्ति इति शङ्कां मनसि निधाय भाष्ये पृष्टं कथं तर्हि इमे शब्दाः प्रतिपत्तव्याः। मया एतावता चिन्तितं प्रतिपदपाठेन सर्वेषां शब्दानां ज्ञानं भवति इति।
किन्तु भवद्भिः यदुक्तं तत् सत्यं नाम आगमकालेनैव अस्य आयुः पर्युपयुक्तं स्यात् इति। तर्हि प्रतिपदपाठस्तु शब्दानां ज्ञाने उपायः नैव भवति, तत्तु निर्णीतमेव। तर्हि लोके प्रयुज्यमानाः गवादयः शब्दाः कथं वा ज्ञातव्याः इत्येवं प्रश्नः विहितः। अत्र भाष्यपङ्क्तौ कथम् इति शब्दः प्रयुक्तः, नाम केन प्रकारेण इत्यर्थे किं शब्दात् किमश्च इति सूत्रेण थमु प्रत्ययः विधीयते। किं थमु अन्ते स्थितस्य उकारस्य सम्बन्धलोपे किं थम् इति स्थिते अत्र प्राग्दिशो विभक्तिः इति तद्धितप्रकरणस्थं सूत्रं तेन सूत्रेण थमु प्रत्ययस्य विभक्तिसंज्ञा अस्ति। तेन किमः कः किमः कः स्याद् विभक्तौ विभक्तौ परतः किं शब्दस्य स्थाने क आदेशः भवति इत्येवं क आदेशे कृते कथम् इति शब्दः निष्पन्नः, नाम केन प्रकारेण इत्यर्थः। तदा भाष्यकारैः समाधानं दत्तं। प्रश्नः पूर्वमुक्त एव। तर्हि केन प्रकारेण गवादीनां शब्दानां ज्ञानं भवति इति प्रश्नस्य समाधानम् उक्तं। किञ्चित् सामान्यविशेषवल्लक्षणं प्रवर्त्यं येन अल्पेन यत्नेन महतो महतः शब्दौघान् प्रतिपद्येरन्। किं पुनस्तत् उत्सर्गापवादौ कश्चिदुत्सर्गः कर्तव्यः कश्चिदपवादः इति भाष्यपङ्क्तयः। भाष्यकाराणाम् अयमाशयः। अत्र सामान्यविशेषवत् इति तद्धितान्तं पदमिदं। सामान्यञ्च विशेषश्च इत्यर्थे चार्थे द्वन्द्वः इति सूत्रेण द्वन्द्वसमासे कृते सामान्यविशेषौ इति भवति। तौ अर्थात् सामान्यविशेषौ यस्मिन् स्तः तत् इत्यस्मिन् अर्थे सामान्यविशेष इति प्रातिपदिकात् तदस्यास्त्यस्मिन्निति मतु इति सूत्रेण मतु प्रत्यये उकारपकारे रणबन्धलोपे सामान्यविशेष मत् इति स्थिते मादुपधायाश्च मतोर्वो यवादिभ्यः इति सूत्रेण प्रत्ययस्थस्य मकारस्य स्थाने वकारादेशे कृते सामान्यविशेषवत् इति सिद्ध्यति। लक्षणस्य विशेषणमिदं, नाम लक्षणं कीदृशं भवेत् इत्युक्ते सामान्यविशेषवद् भवेत् इति। लक्षणं नाम सूत्रम् इत्यर्थः। किञ्चित् सामान्यविशेषवल्लक्षणं प्रवर्त्यं, प्रवर्त्यं नाम प्रवर्तनीयम् इत्यर्थः। प्र इत्युपसर्गपूर्वकात् ऊर्ध्ववर्तने इत्यस्मात् धातोः ण्यत्प्रत्यये कृते प्रवर्त्यम् इति रूपं सिद्ध्यति। येन अल्पेन यत्नेन इत्युक्तं। येन इत्युक्ते यस्य सूत्रस्य प्रणयनेन अल्पेन यत्नेन इत्युक्ते लघुभूतेन उपायेन महतो महतः, नाम महच्छब्दस्य अत्र वीप्सायां द्वित्वं कृतम् इत्युक्ते बहून् शब्दान् इत्यर्थः। एतावत् वीप्सायां द्वितीया बहुवचनान्तमिदं। तथा च अल्पेन यत्नेन बहूनां शब्दानां सिद्धिः भविष्यति इति। किं पुनस्तत् नाम स च अल्पः यत्रः कः इत्युक्ते सामान्यविशेषयोः स्वरूपं किम् इति प्रष्टुः आशयः। नाम सामान्यम् इति भवता उक्तं, विशेषः इत्युक्तं, तयोर्द्वयोः स्वरूपं कथं भवति इति प्रश्नः।
तदानीं समाहितं यथा उत्सर्गापवादौ नाम सामान्यम् इत्युक्ते उत्सर्गः, विशेषः इत्युक्ते अपवादः। उत्सर्गः नाम सामान्यनियमः, अपवादः इत्युक्ते विशेषनियमः। कश्चित् एकः उत्सर्गः इत्युक्ते सामान्यः नियमः कर्तव्यः, कश्चित् नाम एकः अपवादः इत्युक्ते विशेषनियमः कर्तव्यः। अनेन उपायेन बहूनां शब्दानां ज्ञानं सिद्ध्यति इति भाष्यकाराणाम् आशयः। ततः प्रश्नः कृतः, भोः सामान्यम् इत्युक्ते उत्सर्गः इति, एवं विशेषः इत्युक्ते अपवादः इत्युक्तं, कथं जातीयकः पुनः उत्सर्गः कर्तव्यः, कथं जातीयकः अपवादः इति। अत्र कथं जातीयकः इत्युक्ते किं प्रकारकः इत्यर्थः। अत्र पूर्वोक्तया रीत्या केन प्रकारेण इत्यर्थे किं शब्दात् किमश्च इति सूत्रेण थमु प्रत्ययः विधीयते। ततः इत्युक्ते कथम् इत्यस्मात् नाम थमु प्रत्यये कृते सति निष्पन्नः यः कथं शब्दः तस्मात् प्रकारवति, प्रकारवचने जातीयर् इति जातीयर् प्रत्यये कृते कथं जातीयकः इति। अत्र प्रकारवति जातीयर् प्रत्ययेनैव निर्वाहे नाम किं जातीयः इति तावता अलं, किन्तु अत्र किं कृतं, किं शब्दात् थमु प्रत्ययं कृत्वा तस्मात् थमुबन्तात् पुनः जातीयर् प्रत्ययः। तर्हि जातीयर् प्रत्ययेन निर्वाहे सामान्योपक्रमात् नाम थमु प्रत्ययः ततः जातीयर् प्रत्ययः उभयं किमर्थम् इत्युक्ते शिंशपा वृक्षः इतिवत्। नाम थमु प्रत्ययेनापि प्रकारः इत्येव अर्थः लभ्यते, जातीयर् प्रत्ययेन तैव लभ्यते। पुनः किमर्थमिति इत्युक्ते शिंशपा वृक्षः। वस्तुतः शिंशपा इति कश्चन वृक्षविशेषः, अतः शिंशपाः इत्युक्ते सर्वोपि जानाति, पुनः वृक्षः इति कथनस्य आवश्यकता नास्ति। नाम स्पष्टप्रतिपत्त्यर्थं लोके एवं व्यवहारः क्रियते। तद्वत् प्रकृतेऽपि किं जातीयकः इत्येपि अभीष्टे अर्थे सिद्धे सति कथं जातीयकः इत्यत्रापि सामान्योपक्रमः इति। तथा च कीदृशः उत्सर्गः कीदृशो वा अपवादः नाम एकः दृष्टान्तः उच्यताम् येन अहं सुष्ठु जानीयाम् इति शङ्कितुः आशयः। तत्र समाधानमुक्तं, सामान्येन उत्सर्गः कर्तव्यः तद्यथा कर्मण्यण् तस्य विशेषेण अपवादः तद्यथा आतो अनुपसर्गे कः इति। सामान्येन इत्युक्ते साधारणेन नियमेन उत्सर्गः कर्तव्यः, उत्सर्गविधिः रचनीयः, कर्तव्यः रचनीयः। अत्र उदाहरणं दत्तं यथा कर्मण्यण् इति। कर्मण्यण् इति सूत्रेण धातु सामान्यात् अण् प्रत्ययः विधीयते। नाम कर्मवाचके सुबन्ते उपपदे सति धातु सामान्यात् अण् प्रत्ययः। यथा कुम्भकारः कुम्भं करोति इत्यस्मिन् अर्थे कुम्भ अम् इति कर्म उपपदपूर्वकात् डुकुरीकरणे इत्यस्मात् धातोः अनेन इत्युक्ते कर्मण्यण् इति सूत्रेण अण् प्रत्यये कृते णकारस्य अनुबन्धलोपे कुम्भाकृ अ इत्यवस्थायाम् अचोङिति इति सूत्रेण ऋकारस्य ऊर्ध्वो आकारे रपरत्वे च कुम्भकारः। नाम कुम्भं करोति इति कुम्भकारः, नगरं करोति इति नगरकारः, स्वर्णं करोति इति स्वर्णकारः इत्यादिकं तत्र उदाहरणम्। तस्य उत्सर्गस्य विधि तस्य नाम
तस्य उत्सर्गस्य विधेः विशेषेण इत्युक्ते विशेषेण विधिना अपवादः कर्तव्यः। तद् यथा अपवादसूत्रस्य उदाहरणम् आतो अनुपसर्गे कः इति। अनेन सूत्रेण आकारान्तात् धातोः क इति प्रत्ययः विधीयते। यथा गोदः नाम गां ददाति इत्यस्मिन् अर्थे गो अम् इति कर्मोपपदपूर्वकात् डुदायि दाने इत्यस्मात् धातोः वस्तुतः कर्मण्यनिति सूत्रेण अण्प्रत्ययः प्राप्तः। तच्च सामान्यसूत्रं तदपवादसूत्रं भवति आतोनुपसर्गे कः। अत्र दा इति धातुः आकारान्तः वर्तते। पूर्वं गो अम् इति यद्वर्तते स उपसर्गः न भवति। अनुपसर्ग इति हेतोः प्रकृतसूत्रेण कप्रत्यये कृते ककारस्य अनुबन्धलोपे गो दा अ इति स्थिते आतो लोप इति च इति सूत्रेण आकारस्य लोपे गोद अ सुप्रत्ययर्थसर्गे च गोदः इति। एतावत् सामान्यसूत्रस्य उदाहरणं भवति कर्मण्यनिति। एवम् अपवादसूत्रस्य उदाहरणं भवति आदोनुपसर्गे कः। अनया रीत्या अत्र उत्सर्गविशेषभावमाश्रित्य सर्वेषां शब्दानां प्रतिपत्तिः सम्पादनीया इति भाष्यकाराणाम् आशयः। एतावता अयं प्रकट्टकः समाप्तः। नाम शब्दानां प्रतिपत्तौ कः पक्षः आश्रयणीयः इत्युक्ते प्रतिपदपाठः स्वीकर्तुं न शक्यः। किन्तु सामान्यसूत्रमेकम् अपवादसूत्रमेकम् इत्येवं रीत्या विरचय्य तेन सर्वे शब्दाः साधनीयाः इत्येतावत् अयं प्रकट्टकः समाप्तः। सम्प्रति नूतनः अन्यः विषयः किं पुनः आकृतिः पदार्थः आहोस्वित् द्रव्यम् इति। नाम केषाञ्चिन्मते आकृतिः पदार्थः आकृतिर्नाम जातिः इत्यर्थः। इतरेषां मते व्यक्तिः पदार्थः इति वर्तते। यथा मीमांसकानां मते जातिः पदार्थः गामानया इत्यादौ। नैयायिकानां मते व्यक्तिः पदार्थः। तद्रीत्या जातिव्यक्तिपक्षयोः विषये शास्त्रकाराणां भिन्नानि मतानि सन्ति। जातिशक्तिवादिनां मते जातिरेव गवादिशब्दैः अभिधीयते। व्यक्तीनाम् आनन्त्यात् तत्र न तेषां ग्रहणं व्यक्तीनां ग्रहणं नैव भवति। तर्हि व्यक्तीनां भानं नाम द्रव्यस्य भानं कथमित्युक्ते तत् समवायात् जातौ समवायेन वर्तते इति हेतोः व्यक्तेः अर्थात् द्रव्यस्य प्रतीतिर्भवति इति जातिशक्तिवादिनः। व्यक्तिशक्तिवादिनां मते तत् गवादिशब्दवाच्या व्यक्तिरेव। तर्हि जातेः प्रतीतिः कथं भवति इत्युक्ते शक्यतावच्छेदकत्वेन घटत्वं वा गोत्वं वा इत्यादिकं तत्र प्रतीयते इति नैयायिकानां वा मीमांसकानां वा इतरेषां वा मतानि सन्ति। एवं स्थिते वैयाकरणानां मते किं जातिः पदार्थः उत व्यक्तिः इति अत्र शङ्कायाः आशयः। तदानीं भगवता भाष्यकृता समाहितम् उभयमित्याह कथं ज्ञायते उभयथा हि आचार्येण सूत्राणि पठितानि आकृतिं पदार्थं मत्वा जात्याख्यायामेकस्मिन् बहुवचनमन्यतरस्याम् इत्युच्यते। द्रव्यं पदार्थं मत्वा स्वरूपाणाम् इत्येकशेषः आरभ्यते। अत्र उभयथा इत्युक्तं नाम उभाभ्यां प्रकाराभ्याम् इत्यर्थः। तथा च उभय इति शब्दात् थाल् प्रत्यये कृते उभयथा इति शब्दः सिद्ध्यति। आचार्येण
इत्युक्ते भगवता सूत्रकारेण पाणिनिना सूत्राणि पठितानि अष्टाध्याय्यां वृद्धिरादैच् इत्यादीनि सूत्राणि उपदिष्टानि। नाम जातिरपि पदार्थः भवति एवं व्यक्तिरपि पदार्थः भवति इति। अत्र यद्यपि वृद्धिरादैच् इत्यादीनि सूत्राणि जातिः पदार्थो वा व्यक्तिः पदार्थो वा इत्यत्र प्रमाणं नैव भवति, किन्तु अष्टाध्याय्यां सूत्राणि उपदिष्टानि इत्युक्ते वृद्धिरादैच् इत्यारभ्य यानि यानि सूत्राणि उपदिष्टानि तेषु तेषु सूत्रेषु तत्तत् प्रकरणवशात् उभयमपि ज्ञास्यते। कथम् इत्युक्ते आकृतिं पदार्थं मत्वा इत्युक्ते जातिं गवादिशब्दवाच्यत्वेन अभ्युपगम्य जात्याख्यायाम् एकस्मिन् बहुवचनम् अन्यतरस्याम् इत्युक्ते एतदानुपूर्वीकं सूत्रम् उच्यते, नाम उपदिश्यते। एकोऽपि अर्थः वा बहुवद् भवति इत्यत्र सूत्रार्थः। उदाहरणार्थं ब्राह्मणाः पूज्याः इति। अयं ब्राह्मणशब्दः जातिवाचकः, अतः जात्याख्यायां नाम जातौ वाच्यायां सत्याम् एकस्मिन्नपि नाम एकस्मिन् ब्राह्मणे पूज्यत्वेपि ब्राह्मणाः पूज्याः इति विकल्पेन तत्र बहुवचनं प्रोक्तं। बहुवचनाभावे ब्राह्मणः पूज्यः इत्येकवचनान्तमपि रूपम्। यदि व्यक्तिरेव सर्वत्र अभीष्टा स्यात् तर्हि जात्याख्यायाम् एकस्मिन् बहुवचनम् अन्यतरस्याम् इति सूत्रस्य आरम्भः एव न क्रियेत भगवता पाणिनिना, किन्तु इदं सूत्रं प्रणीतमिति हेतोः इदं सूत्रं प्रमाणयति वैयाकरणानां जातौ शक्तिः इति। एवं द्रव्यं पदार्थं मत्वा, अत्र द्रव्यं नाम व्यक्तिः इत्यर्थः। नाम व्यक्तिं शब्दवाच्यत्वेन अभ्युपगम्य स्वरूपाणाम् इति इत्युक्ते स्वरूपाणाम् एकशेष एकविभक्तौ इति सूत्रम्। एकशेषः आरभ्यते नाम एकशेषाख्यं कार्यम् उपदिश्यते। यथा रामौ रामाः, अत्र किञ्चित् विवरीयते। यावन्तो अर्थाः तावन्तः शब्दाः इति कश्चन नियमः। यथा द्वौ घटौ इत्युक्ते वस्तुतः द्विवारं घटशब्दं प्रयुज्य घटघटौ इति वक्तव्यम्। यत्र तु त्रयो वा ततोप्यधिका वा घटाः विवक्षिताः तर्हि तावन्तः शब्दाः प्रयोक्तव्याः। यथा घटघटघटघटाः इत्येवं रीत्या, किन्तु एवं रीत्या लोके कुत्रापि प्रयोगः नास्ति। कुतः इत्युक्ते एकशेषस्य स्वीकारात्। स्वरूपाणाम् एकशेष एकविभक्तौ, एकविभक्तौ यानि स्वरूपाण्येव दृष्टानि तेषाम् एक एव शिष्यते। द्वौ रामौ स्तः इत्युक्ते वस्तुतः द्विवारं राम राम इति प्रयुज्यते, ततः औ प्रत्ययः क्रियते। विभक्तौ स्वरूपम् इत्युक्ते इदमुभयमपि राम राम, अत्र एकस्य शेषः इत्युक्ते एक एव तिष्ठति, अन्यस्य लोपः भवति। ततः शिष्यमाणः शब्दः लुप्यमानार्थाभिधायी इति न्यायेन अवशिष्टः यः एकः रामशब्दः द्वयोः रामयोः विधायको भवति। एवं बहुवचनेपि रामाः घटाः इत्यादवपि बहुषु शब्देषु प्रयुक्तेषु तत्र सारूप्यम् आश्रित्य एकस्यैव शेषः भवति, इतरेषां लोपो भवति। यः शिष्टः सः एव लुप्तानां तावतां सर्वेषाम् अर्थानां बोधकः भवति, स्वस्यापि अर्थस्य बोधकः भवति इति एकशेषस्य अयं कर्मः वर्तते। यदि जातिरेव सर्वत्र अभीष्टा स्यात् तर्हि भगवता पाणिनिना स्वरूपाणाम् एकशेष एकविभक्तौ इति सूत्रमेव नारभ्येत। अतः
जातिरपि वाच्या भवति व्यक्तिरपि वाच्या भवति इत्यत्र भगवतः पाणिनीयं सूत्रद्वयं प्रमाणं भवति। यदि जातिरेव सार्वत्रिकत्वेन इष्टा स्यात् तर्हि स्वरूपाणामिति सूत्रं नारभ्येत। कुतः? जातेः एकत्वादेव एकशब्दप्रयोगः, तेनैव जात्यवच्छिन्न सकलव्यक्त्युपस्थिति संभवः। यदि च व्यक्तिरेव सार्वत्रिकत्वेन इष्टा स्यात् तर्हि जात्याख्यायमिति नारभ्येत। वैयाकरणानां मते तु लक्ष्यानुरोधेन उभयोरपि पक्षयोर्ग्रहणम्। एतावता अस्मिन् पाठे द्वौ अंशौ प्राधान्येन विचारितौ। शब्दानां प्रतिपत्तौ प्रतिपदपाठः नैव उपायः भवितुमर्हति, किन्तु उत्सर्गापवादसूत्रक्रमेणैव शब्दानां प्रतिपत्तिः भवति इति एकः अंशः। द्वितीयः अंशः, व्याकरणशास्त्रे जातिपक्षः अपि आश्रियते व्यक्तिपक्षोऽपि आश्रियते इत्येवं रीत्या उभयोऽपि अस्माकं सम्मतम् इत्येतावता अद्यतनपाठः समाप्तिं गतः इति शम्।